महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। माधवा हे माधवा हे माधवा हे माधवा। देखिए, आज विवाह के ब्राह्म विवाह के अंतर्गत हम लोग सब लोग बारात का स्वागत करने के उपरांत इस परिवार में हमारे गोविंद जी बंसल के परिवार द्वारा स्वागत किया जाता है और तोरण के समय जयमाल होने के पश्चात विवाह विधि, पाणी ग्रहण संस्कार, कन्यादान संस्कार, देवताओं का आवाहन, अग्नि का आवाहन, वैदिक विवाह संस्कार विधि प्रारंभ की जाती है। सबसे पहले देवी देवताओं को साक्षी मानकर अपने वैवाहिक विधि की स्थिति को प्रारंभ किया जाता है और संसार में 8 प्रकार के प्रमुख विवाह होते हैं। उनमें ब्राह्म विवाह की विधि सर्वश्रेष्ठ है, वो इस मंडप में की जा रही है। प्रेम भाव के माध्यम से विवाह मंडप में देवी देवताओं का आह्वान होता है और आज आकांक्षा और निखिल अपने नए जीवन की शुरुआत करने जा रहे हैं। मैं ठीक पढ़ रहा हूँ जहाँ तक हर बेटी संसार में जो भी बेटी है एक नए दिन उसको घर से विदा होना पड़ता ही है और उस मुख्य साधन में उस लड़की के माता पिता सबसे पहले अपने द्वार पर बारात का स्वागत करते हैं और उसके पश्चात इस विवाह की विधि का प्रारंभ होता है। हम लोग पहले वैदिक मंत्रों के माध्यम से देवताओं का आह्वान करेंगे और 8 प्रकार के जो ब्राह्मण विवाह श्रेष्ठतम विवाह है, इसमें भगवान गणपति और अंबिका का आह्वान करने के पश्चात सभी ग्रहों का आह्वान किया जाता है और सभी देवी देवताओं का आह्वान करने के पश्चात वर का जो पूजन होता है, वास्तव में जो वर का पूजन होता है नारायण के समान उसका पूजन किया जाता है। ऐसा ब्राह्म विवाह विधि का विधान है और उस नारायण को हम लोग कन्या के स्वरूप में, लक्ष्मी के स्वरूप में उस कन्या को, नारायण को समर्पित करते हैं। यह संसार की विधि है। उस विधि का वर्णन आज ब्राह्म विवाह के मध्य संगीत में दृष्टिकोण के मूल सिद्धांतों का संवरण करते हुए इस विवाह विधि का मैं प्रारंभ करता हूँ और हमारी संगीत में टीम हिमांशु जी मिश्रा जो अपने गायन के साथ से बीच में जो जो शब्द आएंगे और जो जो गायन कला आएगी उसको प्रस्तुत करेंगे। इनके समस्त संगीत के जानकार वो अपने वाद्य यंत्रों को इनके माध्यम से बजाएंगे। मैंने प्रयास ही किया है ब्राह्म विवाह विधि के अंतर्गत जो आधुनिकता का जितना कम और ब्राह्म विवाह का जितना समावेश किया जा सकता है उतना समावेश करके इस विवाह को करने का साधन बनाया है। ओम अपवित्र पवित्रो वा सर्वावस्थांगतो यः स्मरेत् पुण्डरीकाक्षं भवायाभ्यन्तर। ओम माधवाय नमः, ओम केशवाय नमः, ओम नारायणाय नमः, ओम श्रीकेशाय नमः, ओम हस्तौ वृक्षालनं कुर्यात्। यजमानस्य ललाटे तिलकीकरणम्। ॐ तरणिर्विश्वदारणतोज्योतिष्ठेदादिषु विश्वमाभासिरोचन आदित्या वसवो रुद्रा विश्वे देवा मरुद्गणा तिलकन्ते प्रेच्छन्तु धर्मकामार्थसिद्धये। ॐ सत्यं च मे श्रद्धा च जगच्च मे धनं च मे महच्च मे क्रीडा च मे मोदश्च मे जातं धनिक्यमाणं च मे सूक्तं च मे सुकृतं च मे जीर्णेन कलबन्ध। ॐ पुण्डरीकाक्ष पुनातुः, पुण्डरीकाक्ष पुनातुः। ॐ अपवित्रः पवित्रो वा सर्वावस्थां वा यः स्मरेत् पुण्डरीकाक्षं शवायाभ्यन्तरशुचि। ॐ मङ्गलं भगवान् विष्णु, मङ्गलं गरुडध्वज, मङ्गलं पुण्डरीकाक्ष, मङ्गलाय तनो हरिः। ॐ तदेव लग्नं सुदिनं तदे ताराबलं चन्द्रबलं तदे विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रियुगम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं स्मृते सकलकल्याणं हरिणं यत्र जायते पुरुषं तमजं नित्यं क्रीडामि शरणं। विश्वेशं माधवं दण्डं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं। भगवते नारायणस्मरणं शान्ताकारं भुजगशयनं पद्मनाभं सुरे विश्वाधारं गगनसदृशं मेघवर्णं शुभं लक्ष्मीकान्तं कमलनयनं योगिहृदय वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। भगवद्भ्यां लक्ष्मीनारायणाभ्यां नमः। मङ्गलमन्त्रान् प्रेतौ हरि ॐ। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्भयः पृथिव्यां पयोषधीः पयो दिव्यन्तरिक्षे पयोधाः पयस्वती प्रदिशः सन्तु मह्यं मा विष्णोरसि विष्णो स्नप्रेस्थो विष्णोः स्युरसि विष्णो ध्रुवोऽसि नमसि विष्णवे त्वा देवता भातो दे देवता चन्द्रमा देवता वृषभो आर्द्रा देवताद्या देवता मरुतो देव विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देव अरुणो देवता द्यौः शान्तिरन्तरि शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः। महागणाधिपतये नमः। लक्ष्मी हाथ जोड़िए। ओम लक्ष्मी नारायणाभ्यां नमः, उमामहेश्वराभ्यां नमः, वाणीहिरण्यगर्भाभ्यां नमः, श्रीपुरन्दराभ्यां नमः, मातापितृचरणकमलेभ्यो नमः, गुरुचरणकमलेभ्यो नमः, इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमः। गणेशस्मरणं समकश्चैकदन्तश्च कपिलो लम्बोदरश्च विघ्नो भिन्नाशो विन धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वात्रैतानि नामानि यः पठेत् विद्यारम्भे विवाहे न प्रवेशे निर्गमे सङ्ग्रामे सङ्कटे चैव विघ्नस्य सिद्धायते। शुक्लां वरदनं देवं शशिवर्णं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थ पूजितो यः सुरासुरैः सर्वविघ्नाः तस्मै गणात्। वक्रतुण्ड महाकाय सूर्य। निर्विघ्नं कुरु मे देव सर्वकार्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण। ॐ तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगमस्म। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते येषां नित्याभियुक्तानां योगक्षेमं। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमनं नित्यं क्रीडामि। विश्वेशं माधवं दुण्डिं दण्डपाणं च भैरवं वन्दे काशीं त्वां गङ्गां भवानीं। विघ्नमल्लिकुठाराय गंगलपते नमः। आज गणेश जी पर चढ़ा दीजिए। आज जीवन का हमारे गोविंद जी सपरिवार सपत्नीक कन्यादान सबसे बड़ा दान करने जा रहे हैं। कन्यादान से बड़ा कोई दान नहीं है। इस दान करने का सौभाग्य हर एक व्यक्ति को प्राप्त नहीं होता और हर एक माँ बाप के तकदीर में यदि बेटी प्राप्त होती है, उसी को कन्यादान करने का बड़ा पुण्य प्राप्त होता है और कन्यादान सबसे बड़ा दान है। कहते हैं, इस प्यारी जोड़ी निखिल और आकांक्षा, परमेश्वर की कृपा और सबका आशीर्वाद प्राप्त हो और इस संकल्प के प्रयोजन से भगवान नारायण के समक्ष इस विधि का वर्णन और कन्यादान का क्रम करने से पूर्व अभावतारे श्री सई नाम नदी तीरे अस्मिन् आनंदी म्यूजिकल पार्क अंतर्गते अस्मिन् परम पवित्र मंडपांतर्गते प्रभुवादिनां सत्संवत्सराणां मध्ये 83 दुस्सहस्र रौद्रनाम संवत्सरे रविर उत्तरायणे ग्रीष्म वर्षा ऋतौ महामांगल्य प्रथमासोत्तमे मासे शुद्ध ज्येष्ठ मासे शुभे शुक्ले पक्षे महत्पर्वणितौ पौर्णमास्यायाम् ॐ चन्द्ररात्रितायां तथा च अद्य मूलनाम नक्षत्रे तत्स्वयं ग्रहगुण विशेषण विष्टायां सुपुण्यधौ अद्याम गोत्रोत्पन्नोहम। अपने गोत्र का उच्चारण करें। बंसल गोत्रोत्पन्नोहम गोविंद प्रसाद गुप्तोहम सपत्नी को हम मम आत्मनः श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्ति कामना सिद्ध है। अद्य श्री कन्यादान समय निर्विघ्नतया सिद्ध है। गणपति ग्रहाणां कलशे वरुणाद्यावाहिता देवतानां पूजन पूर्वकम अद्य वरस्य पूजनम कन्यादान च कर्म महं करिष्ये। आप पट्टे पे छोड़िएगा, आप लिखेंगे। पूर्वोच्चारित ग्रह गुण विशेषाविष्टायाम सुपुण्यधौ अद्याम गोत्रोत्पन्नोहम कश्यप गोत्रोत्पन्नोहम। अपना नाम लीजिए। मम आत्मनः श्रुति पुराणोक्त पुण्यफल प्राप्ति कामना सिद्धर्थे कन्यादान ग्रहण समय निर्विघ्नतया सिद्धर्थे आदौ गणपत्यादि सूर्यादि ग्रहाणां मातृकाणां पूजनं कन्यादान ग्रहणं महं करिष्ये। छोड़ दीजिए। ओम तत्पश्चात वाम हस्ते पुष्पाक्षतान्यादाय। बाएं हाथ में पुष्पाक्षत ले लीजिए। एक तंत्रेण पूजनं कुर्यात्। ओम नमो गणेभ्यो गणपति वृषभो नमो भ्रातेभ्यो भ्रातपति वृषभो नमो नमो गृहेभ्यो नमो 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 विरूपेभ्यो विश्वरूपे वृषभो। ॐ अम्बे अम्बिके बालिके नमानयति कषणाशतशोकः सुभद्रिका गाम्भीरव। ॐ द्वयामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमा अभिर्भिः अहेनमानो वरुणे अवोधिर्सुगुन्दमानयायु। ॐ दधानं भङ्गानि मने मने गणायु ददानं सर्वार्थान् निज चरण सेवा सुकृतिने दयाधारं दार निघे। हदास्य तमिह कलये मुखे ते ताम्बूल नयनयुगले ललाटे काश्मीरं मिलनति गले मौक्तिक सुरकाञ्चीषाणि प्रदुकटितटे आनक भजामः त्वां गौरीं नगपतिकिशोरीं माम्बिकायै नमः। ध्यानं समर्पयामि। ॐ पृथिवी त्वया कृता लोका निमित्तं विष्णुना कृता त्वं च धारय मां देवी पवित्रम्। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् पुष्कराद्यानि तीर्थानि गङ्गाद्या सदा आगच्छन्तु महाभागा। ॐ पूजार्थं प्रतिगृह्यताम्। ॐ तत्पश्चात् ॐ मा ॐ तद्वायामि ब्रह्मणा वर्धमान यजमानो अभिर्भिः अहेरमानो पर्वे ओधरसुखं समानयायुः प्रमो मां प्रतिवरणायुषाङ्गायुष परिवाराय नमः। समर्पयामि। ॐ मा कृतेन रजसा वर्धमानो निवेशयन् अमृतं प्रदन् हिरण्येन सविता रसेन देवो याति भुवना। ॐ सूर्याय नमः। सपरिवारेभ्यो नमः। अल्पदेवताभ्यो नमः। आवाहयामि। ॐ इमं देवा असपदनकं धूमधूमं चन्द्राय महते दैत्याय महते जानराजाय नृपेन्द्रियाय यममुख्य पुत्रममुख्यै पुत्रमस्यै विषये गवो दादाधनोत्मागं ब्रह्मणानागुण चन्द्रपुसे नमः। अधिदेवता प्रत्येवताभ्यो नमः। वाहयामि। ॐ अग्नेर्मूर्ध विवाह ककपतिः पृथिव्या अयम् अवाधुरेदागुं शिरिन् भौमाय नमः। ॐ मद्बुद्धस्वाग्ने प्रतिजागृहीतमिष्टा पूर्ते सगुं सृजेत अस्मिन् ददते आदित्यरस्मिन् विश्वे देवा यजमानम् बुधाय नमः। ॐ बृहस्पते अतियतर्यो अर्हाद्विमद्विभा जनेषु यदि दयच्छवसरितप्रह्ला तस्मात् द्रविणं मे। ॐ गुरुवे नमः। ॐ मन्नात् परिसोरसं भ्रमण अपि नक्षत्रं पयः सोमं प्रजापति ऋतेन सत्यमिन्द्रियं विपानुगं सुखमन्दसेन्द्रसेन्द्रि अयमृतं मधु। शुक्राय नमः। ॐ सन्नो देवीरभि आपो भवन्तु सञ्जोरविस्रव मनुष्याय नमः। बाह्यामि स्थापयामि। ॐ कया दत्तक्रिया भुवतु तथा भ्रतः सखा कया सत्तया राहवे नमः। देवता देवता सहितम् आवाहयामि। ॐ केतुं प्रणव केतवे पेशो म्रिया अपेश समुखर्भिरज। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्क्षीयमा सकल ग्रहस्य दक्षिण पार्श्वे अधिदेवताभ्यो नमः। आवाहयामि। ॐ अग्निन्दूतं पुरोदधे हव्यवाहम् एवं आसादय सकल ग्रह वाम पार्श्वे देवताभ्यो नमः। आवाहयामि स्थापयामि। ॐ गौरी पद्मास्ति मेधा सावित्री विद्या दया देवसेना स्वाहा मातरोलो कुलदेवता गणेशेनादिका मृत्यु गौर्यासोष्मादिकाभ्यो नमः। चन्द्रमा मनसोष ओ सूर्यो वजायत श्रोत्रात् प्राणस्य मुखात् कर्मसाक्षिणी चन्द्रनारायणाय नमो नमः। ॐ दधिसङ्कल्पाराभं क्षीरोदारणव नमामि सदं सोम सम्भुरमुकुरभू सर्वेभ्यो मण्डलस्य देवताभ्यो नमः। ध्यानं समर्पयामि। ध्यानार्थे स्वागतां समर्पयामि। चार बार जल से स्नान करवाएं। ओम सिद्धि बुद्ध सहिताय रिद्ध सिद्ध सहिताय महागणपते नमः। पादयोपाद्यं कुरुमुखे आत्मनीं गले सर्वाङ्गे तस्सानीं कलशे वरुणाद्यवाहिता देवताभ्यो नमः। ओम सूर्यादि नवग्रह मंडल देवताभ्यो नमः। गौर्या सूर्यमातृकाभ्यो नमः। ओम वस्त्रोपस्त्रं समर्पयामि। युवा सुवासा परपीडयागात् सौन्दर्यान् सौन्दर्यमाना तन्धीरान् पृथक् मनुषा देवेन्द्र। ओम ब्रह्मञ्च धन्वरस्वमुभयोरराध्योरराम् यस्य देहसैखवः पराता भगवो। ओम तत्पश्चादिपद ओम सर्वोपचारावधेगन्धाक्षरपुष्पाणि समर्पयामि। ओम तद्वायामि ब्रह्मणा बन्धमानसभाषास्ति यजमानो हविर्भिः अहेडमानो धर्मेहवोधिरुषुगुङ्गमा गन्धर्वारान्ध्रादर्शान् धर्मभूतानां ताम्यो। सभी देवताओं के ऊपर चढ़े फूल पर हाथ लगा दीजिए। ओम मुखं किमस्यासीत् किं बाहु किमोरुपादाउ। नाना कालो भवानी फल पे हाथ लगा दीजिए। नैवेद्य चढ़ाए नैवेद्य पे हाथ लगा दीजिए। ओम नाभ्या आसीदन्तरिक्षं देव तथा लोकां यत्पुरुषेण हविषा देवाय किमतन्वतापसन्तोषाणि। 500 रुपये दूसरे के चढ़वा दो। ओम तत्पश्चात ओम सूर्यादि नवग्रह मंडल देवताभ्यो नमः। सिद्धि बुद्धि सहिताय रिद्धि सिद्धि सहिताय महागणपते नमः। ओम ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकयासीत सदाधार प्रथविन्द्यामुदेमां कस्मै देवाय हविषा विधेम। ओम तत्पश्चात हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो अनंत पुण्यफलितं ततः प्रयच्छ मे। ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेकयासीत सदाधार पृथिवीं द्यामुदेमां कस्मै देवाय हविषा विधेम। हाथ जोड़कर नमस्कार करें। ओम विघ्नेश्वराय सुरप्रियाय लंबोदराय सकलाय जगद्धित नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो। या श्री स्वयं सुकृतिनां भवने स्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धि श्रद्धा सतां कुलजन प्रभवस्य लज्जा तं त्वं नतास्म परिपालय देवि विश्व। ॐ ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानु शशि भूमि सुतो बुध गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ॐ या स्त्री स्वयं सुकृतिनां भवने स्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धि श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वं नतस्त्व परिपालय देवि। ॐ वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कभन्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं। नमः शिवाभ्यां नवयौवनाभ्यां परस्परस्रष्टिवपुरुधराभ्यां नगेन्द्रकन्या रसकेतनाभ्यां नमो नमः शङ्कर पार्वती। नमस्कारान् समर्पयामि। अनेन पूजनेन सूर्यादि नवग्रह मंडल देवता गौर्यादि षोडश। ओम सूर्य ओम श्री सिद्ध बुद्धि रिद्धि सिद्ध सहिताय कलशे वरुणाध्यावाहिता देवता सहित श्री महागणपति देवता प्रसन्ना वरदा भव विवाह निर्विघ्नतया सिद्ध्यर्थे सिद्धिश्च विधीयताम। आज हमारे निखिल जी एकाकी जीवन में बैचलर जो शब्द था वो इनके जीवन से हट जाएगा और आज जो है वैवाहिक जीवन में ये बंधने जा रहे हैं और। इसके पश्चात हमारे यहाँ वास्तुतः जो वर का पूजन है, वर का संज्ञा हमारे नारायण के स्वरूप में कही गई है और वर के संज्ञा के स्वरूप में आज गोविंद जी इनका पूजन करेंगे और उसके पश्चात कन्या के स्वरूप में इनको कन्या प्रदान की जाएगी। ऐसी ब्राह्म विवाह की विधि है। ओम नारायणा। हे माधवा, हे माधवा, हे कृष्ण कृष्ण हरे कृष्ण, जगमग होवाए अंगना। चांद सूरज सितारे झुक चरणों में सारे, चांद सूरज सितारे झुक चरणों में सारे, आज धूम धूम करे अंगना। कृष्ण कृष्ण हरे कृष्ण, जगमग होवारे अंगना। कृष्ण कृष्ण हरे कृष्ण, जगमग होवारे अंगना। कृष्ण कृष्ण हरे कृष्ण, जगमग होवारे अंगना। देखिए, आपने दही चढ़ा है और उसके अंदर शहद मिला हुआ था और घी मिला हुआ था। ये चाटने का आशय मूल सिद्धांत में है हमको बल की, आयुष्य की और जन्म में, जीवन में पति पत्नी के बीच में मधुरता प्राप्त हो, इसलिए मधुपर्क का सेवन किया जाता है। अब आपके शास्त्र के अनुसार जो ये मंत्र मैं बोल रहा हूँ, इन अंगों का स्पर्श करेंगे। इससे अर्थ ये होता है कि इन अंगों के स्पर्श करने से मंत्रों के माध्यम से वर्षों पर्यंत इन अंगों में किसी प्रकार का अवरोध नहीं होता है, बिल्कुल सटीक चलते हैं। ऐसा भगवान की कृपा का मंत्र है। बांग में आशीष बांग में आशीष, ओम नसुर में प्राणोस्तु, ओम अक्षुणों में चक्षुस्तु, अक्षुणों में चक्षुस्तु, ओम सूत्रोर में सूत्रमस्तु, ओम बाहुर में बलमस्तु, ओम पूर्वोर में ओजस्सस्तु, ओम अरिष्टान में सर्वांगानि। तत्पश्चात गौर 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 माता रुद्राणाम द्वैतानाम सादित्यानाम सेनाभिं प्रणुवोचम चिकित्सूचनाय मागानां मृतिं विदिष्ट मम च यजमानस्य कुर्वान्। दुर्वा का वो एक आप पकड़िए, एक कोना आप पकड़िए, एक कोना आप पकड़िए। ओम गौर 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 माता रुद्राणाम माता रुद्राणाम द्वैतानाम साध्य मम च यजमानस्य द्वयो पाप माता तोड़ दीजिए। ओम तत्पश्चात ओम हस्ते निर्मादाय कन्यादानार्थी ओम हस्ते निर्मादाय कुर्यात् 200 रुपये। पूर्वोच्चार्थ विशेषण विष्णायाम सुप्रनिधौ अधियाम गोत्रोत्पन्नोऽहं शुद्ध ज्येष्ठमासे शुक्ले पक्षे पौर्णमास्यायां चंद्ररात्रन्यतायां मूर्णां नक्षत्रे सुग्रहविशेषण विष्णायां गोत्रः बंसल गोत्रोत्पन्नोऽहं गोविंद प्रसाद बंसल सपत्नी को हम प्राप्ति कामनया सिद्धर्थे मम कन्या आकांक्षानां कन्या दानसांगता सिद्धर्थम्। ओम मधुपर्क दृढ़च्छेदनार्थे इदं हस्तगृहीतं द्रव्यं गोपयपानार्थं यथानां गोत्राय ब्राह्मणाय दातुमहं पुत्रेत। इस पट्टे पे छोड़ दीजिए। ओम हाथ जोड़िए। ओम गोभ्यो नमः, ओम गोभ्यो नमः, ओम गोभ्यो नमः। अग्निस्थापनं कुर्यात्। ओम अग्निन्दूतं पुरोदधे हव्यवां आशानयानि। अग्निं दूतं पुरोदधे हव्यवाहं ओम शांडिल गोत्राय। देखिए अग्नि का गोत्र है, शांडिल गोत्र है और अग्नि का आह्वान है। योजक नाम अग्निम आवाहयामि स्थापयामि। यहाँ पे योजकाग्नये नमः। ओम योजकाग्नये नमः। अग्निम आवाहयामि स्थापयामि पूजयामि। शांडिल गोत्राय। अग्निं दूतं पुरोदधे हव्यवाहमुपब्रुवे देवं आसादयाति। कन्या को बुलाया जाए। कौतुकागारात कन्या मानियो। पैर सिखा के पायल धोके बिछिया की कली करी रे विश्वमाभास ऐसे देखा कि कुछ हो गया कुछ और गणनी ऐसा करूँ जो भगवान अटल सुहाग दुनिया मंगलम पार्वतीनाथ मंगलाय। ओम कन्यां कनक संपन्नां कनकाभरणयुतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोक जिगीषया विश्वंभरः साक्षिभूता असाक्षिण्य सर्वदेवता। शुक्ले पक्षे पौर्णमास्यायां चंद्ररात्रन्यतायां मूल नाम नक्षत्रे गोत्रः बंसल गोत्रोत्पन्नोहम। अपने नाम का उच्चारण करें। गोविंद बंसल सपत्नी को हम सपुत्रोहम ममात्मना स्तुति पुराणोक्त पुण्य फल प्राप्ति कामना अस्मिन् परम पवित्र यज्ञ मंडपांतर्गते प्रभारिणां सहस्रसहस्राणां मध्ये 378सहस्र अद्याम गोत्रस्य गोविंद जी बंसल पुत्रीम अथ ओम लौ ललाटस्थले ज्वालाहौ तव हि गले करलदा लेखा च नीलाकृति सर्वांगे पिच दृष्टिकर्षण करी कर्पूर कांति परा यस्यांके पिच कापि पंकजमुखी कस्मै चिदस्मै नमः। काशी मंदिर संस्थायो अद्याम गोत्र से कश्यप गोत्र से शिवनाथ जी पुत्रायो अद्याम गोत्र से बंसल गोत्र से लाला चंद्रभान जी प्रपौत्रीम अद्याम गोत्र से बंसल गोत्र से लाला ओम प्रकाश जी पौत्रीम अद्याम गोत्र से बंसल गोत्र लाला गोविंद जी पुत्रीम अद्याम गोत्र से कश्यप गोत्र से लाला महावीर चौधरी पौत्रायो अद्याम गोत्र से कश्यप गोत्र से लाला शिवनाथ जी पुत्रायो अद्याम गोत्र से बंसल गोत्र से लाला चंद्र भमान सहित ओम तुभ्यमाम सम। इसके हाथ में, इस लड़के के हाथ में दो सारा सामान। हाँ, ये निखिल जी के हाथ में दो सारा सामान। ओम पत्नीत्वेन सहधर्माचरणाय सहधर्माचरणाय पत्नीत्वेन तुभ्यं संप्रददे। यहाँ जमीन में लगाओ दोनों ने हाथ झुको। ओम सहपधर्माचरणाय द्यौस्त्वाददात् पृथिवी त्वामृतनादु गोदात् कस्मादात् अदात् कामुदात् कामायादात् कामुदात् दत्तं वै समाश्रय कन्ये माकृतो भूया कन्ये मे देर्थम इदं हस्तग्रहितं सुवर्ण अंगुलिकम यथा नाम बच्ची की है कि इनकी है? आकांक्षा नामनी बराय निखिल कुमार बराय तुभ्यमहम संप्रदे। इनके हाथ में दे। दक्षिणात्वेन तुभ्यमहम संप्रदे स्वस्ति इति प्रश्नं ब्रूयात। पहना दीजिए।